तानि च द्रव्याणि षट् प्रकृतिकालशुद्धसत्त्वधर्मभूतज्ञानजीवेश्वरभेदात् तत्तज्जडाजडरूपयोर्मध्ये जडलक्षणमुच्यते अमिश्रसत्त्वरहितं जडविधि तद्विधं प्रकृतिकालभेदात् तत्र प्रकृतिः कालश्चेति। तानि च द्रव्याणि षट् द्रव्यम् अद्रव्यम् इत्येवं रूपेण तत्त्वस्य द्वैविध्यं प्रदर्शितमासीत्, प्रमेयस्य द्वैविध्यं प्रदर्शितमासीत्। तत्र द्रव्यं षड्विधम्। द्रव्याणि षट् तत्र द्रव्याणि नवैव इत्यस्ति। द्रव्यं षट् इति चेत् कथम्? जडम् अजडमिति विभज्य जडं द्विविधम् अजडं चतुर्विधम्। जडं द्विविधं प्रकृतिकालभेदे, अजडं चतुर्विधं पराक् प्रत्यक् जीव ईश्वर भेदात्। नहीं शुद्धसत्त्वं धर्मभूतज्ञानं जीवेश्वर भेदात्। एवम् आहत्य तत्र पराक् प्रत्यक् इति विभज्य पराक् द्विविधं प्रत्यक् द्विविधम् इत्युक्तम्। प्रत्यक् तत्त्वमेव जीवेश्वर रूपेण भवति, पराक् तत्त्वमेव धर्मभूतज्ञानं शुद्धसत्त्वं धर्मभूतज्ञानं एवञ्च नित्यविभूतिः इति भवति। पराक् प्रत्यक् इति विभागं परित्यज्य पश्यामः चेत् नित्यविभूतिः धर्मभूतज्ञानं जीवेश्वरौ आहत्य चत्वारि, जडं द्विविधं प्रकृतिकालः आहत्य एते चत्वारि एतद्द्वयम् आहत्य षट् इति कृत्वा षड्द्रव्याणि। द्रव्यस्य दृष्ट्या तु षड्भेदाः। अतः द्रव्याणि षट् इति वदति। प्रकृतिकाल शुद्धसत्त्वं तदेव नित्यविभूतिः, धर्मभूतज्ञानम् एवञ्च जीवः ईश्वरः। जीवः एवञ्च ईश्वरः इति इमौ द्वावपि ज्ञानस्वरूपौ ज्ञानघनौ। एकस्य जीवस्य तु संकोचविकासादिकं भवति, परमपुरुषस्य ज्ञानस्वरूपम् इत्याकारकम् अप्रच्छन्नं भवति, कदापि संकुचितं न भवति। उभावपि ज्ञानस्वरूपौ। तयोः द्वयोः जीवेश्वरयोः यत् विषयज्ञानं तत् धर्मभूतज्ञानम्। एवञ्च ज्ञाने ज्ञानम् इत्यर्थः। ज्ञानस्वरूपे जीवे ज्ञानमुत्पद्यते। स्वतः अयं जीवः ज्ञानस्वरूपः, स्वतः अयं जीवः ज्ञानस्वरूपः। ज्ञानस्वरूपे जीवे यतीन्द्रमत दीपिका विषयकं ज्ञानमुत्पद्यते, वेदार्थ संग्रह विषयकं ज्ञानमुत्पद्यते, श्रीभाष्य विषयकं ज्ञानमुत्पद्यते, घट पट कुड्य कुसूलादि विषयकं ज्ञानमुत्पद्यते। एतद् विषयज्ञानम्। ज्ञाने उत्पद्यमानमिदं ज्ञानं, ज्ञानस्वरूपे जीवात्मनि उत्पद्यमानमिदं ज्ञानम्। अतः इदं ज्ञानं धर्मः भवति। तच्च ज्ञानं धर्मिज्ञानं। किं ज्ञानं? जीवस्वरूपं यत् स्वरूपरूपं ज्ञानं वर्तते तत् धर्मिज्ञानम्। इदं धर्मज्ञानम्।
अतः उभयोर्मध्ये भेदः अवगन्तव्यः इति दृष्ट्या एव एतस्य ज्ञानस्य कृते धर्मभूतं ज्ञानम् इत्येवं रूपेण पृथक् नाम दत्तम्। समझ में आया? अतः एतद् धर्मभूतज्ञानमपि एकं द्रव्यम्। एवञ्च शुद्धसत्त्वमेव नित्यविभूतिः। साक्षात् परं ब्रह्मलोकः, मोक्षः, अक्षरं धाम, विभिन्नैः दार्शनिकैः विभिन्नैः शब्दैः व्यवह्रियमाणः सः लोकः। कश्चन गोलोकः इति वदति, कश्चन वैकुण्ठमिति वदति, अपरः कश्चन अक्षरं धाम इति वदति, अन्ये केचन अन्यान्यशब्दैः व्यवहरन्ति। तादृशं तत् शुद्धसत्त्वमयं जगत्। त्रिपाद्विभूतिः, नित्यविभूतिः। प्रकृतिलोकापेक्षया त्रिगुणितम् ऐश्वर्यं तत्र। तादृशरूपेण विद्यमानः सः शुद्धसत्त्वमयः लोकः। तत्र रजस्तमसोः सम्बन्धः एव नास्ति। अत्र प्रकृतौ एव, प्रकृतिलोके एव रजस्तमसोः सम्बन्धः तत्र नास्ति। तादृशः सः नित्यविभूतिलोकः। तदपि एकं द्रव्यम्। तत्रैव परमपुरुषः परस्वरूपेण विराजते। ईश्वरः पञ्चधावस्थितः परव्यूह विभव इत्यादि अस्ति खलु। तत्र परस्वरूपेण परमपुरुषस्य स्थितिः। यञ्च आश्रयितुमेव समेषां सर्वेषां प्रयासः, यञ्च प्राप्तुं सर्वेषाम् अस्माकं प्रयासः, प्रवृत्तिः, उपासनादिकं निखिलमपि। तादृशं तत् शुद्धसत्त्वम्। एवं जडरूपेण विद्यमानः एषः प्रकृतिलोकः। एषः प्रकृतिलोकः कालाश्रितः। कालमाश्रित्य खलु वर्तते। समय का पाबंदी में रहते हैं, है ना? अतः सः कालः अपि एकं द्रव्यं, तदपि जडं द्रव्यम्। किन्नाम जडं किन्नाम अजडं तदपि अग्रे समायाति, पश्यामः। प्रकृतिकालयोः जडत्वम् अन्येषां चतुर्णां केषां शुद्धसत्त्वनित्यविभूति शुद्धसत्त्वधर्मभूतज्ञानजीवेश्वराणाम् अजडत्वम्। तत्रापि शुद्धसत्त्वजीवेश्वरयोः पराक्त्वं, शुद्धसत्त्व धर्मभूतज्ञानयोः पराक्त्वं जीवेश्वरयोः प्रत्यक्त्वम्। तदपि अस्माभिः आलोकनीयम्। तत् कथम् इति पुनः विचारयामः इदानीमेव। अतः प्रकृतिः एवञ्च कालः जडद्रव्यम्। शुद्धसत्त्वं धर्मभूतज्ञानं जीवः ईश्वरः इत्येते चत्वारः अजडद्रव्यमित्याहत्य षड्द्रव्याणि। जड अजड रूपेण विभागः यद्वर्तते तत्र किन्नाम जडम्? प्रकृतिकालयोः जडत्वेन रूपेण ग्रहणं खलु। तर्हि जडस्य लक्षणं भवति अमिश्रसत्त्वरहितं जडम्।
सत्वरहितं जडम्। सत्वरहितम् इति चेत् तत्र मिश्रसत्वम् अमिश्रसत्वम् इत्येवं रूपेण सत्त्वस्य द्विधा विभागः। सत्त्वस्य सम्बन्धः यत्र भवति तत् मिश्रसत्वम्, सत्त्वस्य सम्बन्धः यत्र न भवति तत् अमिश्रसत्वम्। अमिश्रसत्वेन रहितं नाम कोऽर्थः? सत्त्वसहितम् इत्यर्थः। तादृशं जडम्। सत्त्वसहितं किं भवति? किं भवति? सत्त्वभिन्नम् अन्यत् गुणद्वयं किम्? रजस्तमसी भवति इत्यर्थः। अतः सत्त्वसहित रजस्तमसोः स्वरूपं जडे भवति। सत्त्वरजस्तमोमयी प्रकृतिः इति खलु उच्यते। सत्त्वरजस्तमोमयत्वं जडत्वम् इत्यर्थः। तर्हि अजडमिति चेत् अग्रे उच्यते विश्वसत्त्वमयत्वम् इत्यादि रूपेण, तदग्रे पश्यामः। एतादृशरूपेण विद्यमानमिदं जडं प्रकृतिकालरूपेण द्विविधम्। तर्हि प्रकृतिः का? कालः कः? तयोर्मध्ये भेदः कः? प्रथमा प्रकृतिः तत्स्वरूपं भवति। सत्त्वरजस्तमोरूप गुणत्रयाश्रयरूपा प्रकृतिः। गुणत्रयस्य आश्रयः सत्त्वं रजः तमः इति एतत्त्रयम्। नाम प्रकृतिमण्डले सर्वेषु पदार्थेषु सत्त्वरजस्तमोमयत्वं वर्तते इत्यर्थः। तर्हि लोके पदार्थानां सृष्टिः इति भवति, नाशः इति भवति, उत्पत्तिः इति भवति, लयः इति भवति। तत् कथं, कीदृशम् इत्यादिकं तु अग्रे उपपादयति। सा प्रकृतिः मूलरूपेण विद्यमाना या वर्तते सा सत्त्वरजस्तमोमयी नित्या। यथा अग्रे जीवेश्वरो नित्यौ धर्मभूतज्ञानं नित्यविभूतिः नित्या है ना, तथा इयं प्रकृतिः अपि नित्या। सूक्ष्मरूपेण नित्या, स्थूलरूपेण अनित्या इत्यर्थः। कार्यरूपेण अनित्या, कारणरूपेण नित्या इत्यर्थः। एषा प्रकृतिः अपि परमपुरुषस्य शरीरम्। जडरूपा एषा प्रकृतिः अपि परमपुरुषस्य शरीरम्। यथा च एषः जीवः परमपुरुषस्य शरीरं तथा। एताभ्यां द्वाभ्यां चिदचिद्भ्यां विशिष्टः एव सः परमपुरुषः ईश्वरः एकः, अन्यः द्वितीयः नास्ति। अद्वैतस्वरूपः सः ईश्वरः।
अतः तदद्वैतम् एताभ्यां द्वाभ्यां विशिष्टम्, अतः विशिष्टाद्वैतम्। समझ में आ रहा है? तादृशः एषः ईश्वरः, ईश्वरस्य इदं शरीरं प्रकृतिः, सा प्रकृतिः सत्त्वरजस्तमोमयी। यच्च सत्त्वरजस्तमोमयत्वं प्रकृतेर्लक्षणं सांख्याः उपपादयन्ति तदेव अङ्गीक्रियते, तत्र विरोधः नास्ति। प्रकृतिः एव जगत्कारणम् इत्येवं रूपेण तैः यदुपपाद्यते तन्न अङ्गीक्रियते। प्रकृतेः अपि कारणभूतः सः परमपुरुषः। यस्मिंश्च परमपुरुषे एषा प्रकृतिः अपि कारणरूपेणापि लीना भवति, है न? अतः सत्त्वरजस्तमोमयी एषा प्रकृतिः नित्या, न क्षरति एषा प्रकृतिः, नाशो नास्ति, अक्षरा। यथा अक्षरः सः परमपुरुषः, अक्षरञ्च परमपुरुषस्य धाम, तथा एषा प्रकृतिः अपि अक्षरा न व्येति। तस्य शरीरं नष्टो न भवति खलु। यदि प्रकृतिः नष्टा भवति तर्हि एषः जीवः अपि नष्टः भवति, नाशो नास्ति जीवस्य, सङ्कोचविकासादिकमस्ति, है न? समझ में आ रहा है? नित्या अक्षरा एषा प्रकृतिः, एषा प्रकृतिः एव अविद्या। विद्या भिन्ना, ज्ञानात् भिन्ना, ज्ञानस्वरूपा न खलु, अज्ञानस्वरूपा एषा प्रकृतिः। जीवः ज्ञानस्वरूपः, एषा प्रकृतिः अज्ञानस्वरूपा। यतोहि जडं खलु, अचिद्द्रव्यं, चित्त्वं नास्ति, अतः एषा एव प्रकृतिः अविद्या। एषा प्रकृतिः सत्त्वरजस्तमोमयी या वर्तते सा एव परमपुरुषस्य शरीरभूता मायावे। सः परमपुरुषः मायया विशिष्टः मायी। मायां तु प्रकृतिं विद्यात् मायिनं तु महेश्वरम्। महेश्वरः ईश्वरः सः ज्ञानस्वरूपः परमपुरुषः मायी। माया अस्मिन् अस्ति इति मायी खलु, एषा तु माया। मायामेतामुपादाय एव परमपुरुषः सृजति। मायाम् अवलम्ब्य प्रकृतिमाश्रित्य स्वां प्रकृतिमेव उपादाय परिपूर्णं जगत् सृजति, है न? तस्यां मायायां येनं चेतनं पातयति तदेव चिन्तयतु अस्माकं सर्वेषां। सा मायापि नित्या, प्रकृतिरपि नित्या, प्रकृतिः नित्या, एषः चेतनः अपि नित्यः। मायाम् इमां प्रकृतिम् एवञ्च जीवम् येनं चेतनं मिथ्यां वदन्ति अन्ये दार्शनिकाः। परन्तु वयम् एतस्याः प्रकृतेः एवञ्च एतस्य चेतनस्वरूपेण परिदृश्यमानस्य जीवस्यापि नित्यत्वं वदामः, सत्यत्वं वदामः, मिथ्यात्वं न ब्रूमहे। यद्यपि एषः चेतनः तस्य परमपुरुषस्य शरीरं कार्यावस्थायां कारणावस्थायां च, कार्यावस्थायां विस्तृतः, कारणावस्थायां सूक्ष्मः,
कारणावस्थायां नाम रूप विभाग अनर्हः, कार्यावस्थायां नाम रूप विभागैः एषः विस्तृतः। भार्गव भगवत् इति नाम्ना एतादृश भौतिक शरीर स्वरूपेण फरणीतः मेलुकोटे पर्यन्तं व्याप्त्या पूर्णरूपेण व्याप्तः आच्छन्नः। कारणावस्थायाम् एतत् किमपि नास्ति, न नाम न रूपं न किमपि, है न? तादृशः एषः जीवः। एषा प्रकृतिः अपि जडरूपेण परिदृश्यमान एतादृश विस्तारः अस्य विभिन्न राज्य रूपेण, विभिन्न लोक रूपेण, ग्रामादि रूपेण, भवनादि रूपेण, स्थानादि रूपेण, विभिन्न पदार्थ रूपेण च विस्तारः। एतादृशस्य एतस्य जगतः अपि सूक्ष्म अवस्था इत्येवं रूपेण वदामः चेत् प्रकृतेः परमपुरुषे कारणावस्था रूपेण अवस्थानं यत्र च नामरूप विभागादिकं किमपि नास्ति। तादृशः एषः परमपुरुषः स्वकीयं शरीरमेव विस्तारयति, है न? तदपि शरीररूपेण विद्यमान प्रकृतेः एवञ्च एतस्य चेतनस्य विषये परमया कृपया अपार करुणया एतेषां चेतनानाम् उद्धारः भवेत्, परमपुरुष साक्षात्कारपर्यन्तं गतिर्भवेत्, एतेषां चेतनानां प्रारब्धकर्मादिकं निखिलमपि शीघ्रं उपभुक्तं भवेत्, संस्कृतः भवेत्। तदर्थं तद्वारा अचेतनानां कृतेपि संस्कारं प्रयच्छति। तान्यपि खलु संस्कृतानि भवन्ति। इदानीं घटरूपेण वर्तते, ततः वस्त्ररूपं प्राप्नोति, अन्यादन्यत् स्वरूपं प्राप्नोति अग्रे अग्रे। अन्ततो गत्वा तस्मिन् सुप्तरूपेण विद्यमानं चैतन्यांशमपि प्रफुल्लितं भवति, जीवस्वरूपं प्राप्नोति, चेतनो भवति, जीवो भवति, उपासनायोग्यत्वं च प्राप्नोति। प्रत्येकस्मिन्नपि शरीरे अनेन जीवेन आत्मना अनुप्रविश्य परमपुरुषः अचित् पदार्थाः इमे सर्वेपि चिदा जीवेनैव खलु पूरिताः भवन्ति। अतः तादृशः सः परमपुरुषः एतेषु परमकरुणाविशिष्टः सन् पदार्थान् सर्वान् अपि संस्करोति, चेतनान् सर्वान् अपि संस्कारप्रदानपुरस्सरम् अग्रे अग्रे उन्नयति। तत्र एषा माया अविद्या अक्षरा इत्यादि रूपेण उच्यमाना प्रकृतिः अपि एका। अतः एनां प्रकृतिं नित्याम् अक्षराम् अविद्यां मायाम् इति च विभिन्नैः शब्दैः व्यवहरन्ति। विभिन्नैः शब्दैः एषा वाच्या प्रकृतिः तस्याः भगवत्सङ्कल्पाधीन गुणवैषम्यात् कार्योन्मुखावस्था अव्यक्तशब्देन उच्यते। एषा व्यक्ता इदानीं प्रपञ्चरूपेण, कार्यरूपेण नास्ति, ततः पूर्वावस्था अव्यक्तावस्था, कारणावस्था अव्यक्तावस्था। अतः एषा
प्रकृतिः कारणावस्थायां भगवत् शरीररूपेण भवति, अव्यक्तरूपेण भवति। यथा जीवः अपि अव्यक्तरूपेण भवति खलु कारणावस्थायां, नामरूपविभागानर्हदशा, सा एव अव्यक्तावस्था। अतः प्रकृतेः अव्यक्ता इत्यपि अपरं नाम। यदा च एतस्यां मायायां प्रकृतौ गुणस्य विषमता, सत्त्वरजस्तमस्सु विषमता भवति, तदानीं सृष्टिः। तमसः आधिक्यं चेत् तामसिकपदार्थरूपेण सृष्टं भवति, रजोगुणस्य आधिक्यं चेत् राजसपदार्थरूपेण सृष्टा भवति प्रकृतिः, है न? सत्त्वस्य आधिक्यं चेत् सत्त्वभूयिष्ठत्वेन रूपेण सत्त्वासात्विकपदार्थरूपेण माया एव एषा सृष्टा भवति। मन्दिरादिषु सर्वत्रापि स्तम्भादिरूपेण, आवारकादिरूपेण, द्वारादिरूपेण सत्त्वस्य आधिक्यम्। अन्यथा बहुवर्षपर्यन्तं परमपुरुषस्य साक्षात् अर्चामूर्तेः दिव्यमङ्गलविग्रहस्य पुरतः स्तम्भरूपेण अवस्थानम् अचेतनमेव तद्ध्रुव्यम्। सत्त्वाधिक्यमस्ति, अतः सात्विकेषु कार्येषु यथा भवेत् तथा एतेषां सृष्टिः, धर्मग्रन्थादिरूपेण। गुणविषमता यदा भवति, गुणे विषमता यदा भवति तदानीं सृष्टिः। सात्विकपदार्थाः, राजसपदार्थाः, तामसपदार्थाः। तामसपदार्थानां कृते तु गणना एव नास्ति। केचन राजसपदार्थाः अपि वर्तन्ते, यानादिकं डस्टर्, रोल्स् राय्स्, ओडी, ओप्पो, एतेषां सर्वेषां रजोगुणभूयिष्ठत्वेन रूपेण, आधिक्यरूपेण सृष्टिः राजसपदार्थः। केचन आहारपदार्थाः अपि राजसाः भवति खलु, रजोगुणभूयिष्ठत्वेन। तेषाम् आस्वादे, तेषां स्वीकारे तद्गुणमेव वर्धते, अनेन ज्ञायते एषः राजसपदार्थः। केषाञ्चित् पदार्थानाम् उपयोगेनैव एषः पदार्थः कः इति अस्माभिः अवगन्तुं शक्यते। नाम सात्विकराजसतामसरूपेण ते पदार्थाः सृष्टाः भवन्ति। सत्त्वाधिक्यं, रजोगुणाधिक्यं, तमोगुणाधिक्यं तत्र अस्माभिः अवगन्तव्यम्। एवञ्च गुणे विषमता तदानीं सृष्टिः। समावस्था चेत् कारणरूपेण अवस्था, है न? अतः सत्त्वरजस्तमोमयी समानरूपेण, तमोमयत्वं यदा समानरूपेण भवति तदानीं कारणावस्था, अव्यक्तावस्था। कुत्रापि एकत्र उन्मिषता भवति तदानीं सृष्टिः, कार्यावस्था। अतः गुणे विषमता भवति पदार्थेषु, तत्र किं कारणं? भगवत्सङ्कल्पः। भगवान् सङ्कल्पं करोति एतस्मिन् एतादृशस्य गुणस्य विषमता भवेत्, तदानीं सः तादृशपदार्थरूपेण सृष्टो भवति। ओडी मध्ये रजोगुणस्य भूयिष्ठत्वं भवति, ओडीरूपेण सृष्टं भवति। आडीरूपेण वा ओडीरूपेण। सत्त्वगुणस्य भूयिष्ठत्वं भवति भगवान् मन्दिरस्य स्तम्भरूपेण। लाल पत्थर, सफेद पत्थर का स्तंभ विशिष्ट रूप अक्षरधाम का स्तंभ के रूप में आ जाएगा, या तो वेड रोड का मंदिर का स्तंभ के रूप में आ जाएगा, या तो भरणी धाम में, मंत्र धाम में
भगवान के सामने वहां पर स्तंभ के रूप में आ जाए, सत्व आधिक्य रूपेण सृष्टि ही करता। साधु शरीर अचेतन शरीरं खलु, अचेतनम् सत्त्ववैशिष्ट्यम् अधिकं भवति, अतः साधु शरीररूपेण समायाति। रजो आधिक्यमस्ति, अतः रजोगुणभूयिष्ठाः ये वर्तन्ते, राजसाः राजानः वा अन्ये वा अधिकारिणः, तेषां शरीररूपेण समायाति। अचेतनं खलु राजसगुणभूयिष्ठाः प्राणिनः वर्तन्ते, तेषां शरीररूपेणापि समायाति। अतः गुणविषमता याः संकल्पं परमपुरुषः करोति, स परमपुरुषसंकल्पात् गुणे विषमता तदनुगुणं सृष्टिः, अनुगुणः कार्यविस्तारः। सात्विक राजस तामस रूपेण पदार्थानाम् अचेतनानाम् एतेषां प्रकृति रूपेण विद्यमानानां सृष्टिः इत्यर्थः। भगवत् संकल्पाधीन गुणवैषम्यात् कार्योन्मुखावस्था, गुणवैषम्यात् तदानीं सा अव्यक्तावस्था, अव्यक्ता व्यक्ता भवति इत्यर्थः। तस्मात् महान् उत्पद्यते, अव्यक्तात् महतः उत्पत्तिः, महत्तत्वरूपेण तद्भवति, महत्त्वं प्राप्नोति। विस्तारः, कार्यविस्तारस्य क्रमः कीदृशः इति। स महान् सात्विक राजस तामस भेदात् त्रिधावस्थितः। सात्विको महान्, राजसो महान्, तामसो महान् इत्येवं रूपेण तस्य तदानीमेव अवस्थायाः विभागः इत्यर्थः। तर्हि महत्तत्वात् अहङ्कारस्य उत्पत्तिः। तदानीं महत्तत्वमेव त्रिविधं खलु, अतः अहङ्कारोऽपि त्रिविधः भवति। सात्विक अहङ्कारः, राजसाहङ्कारः, तामसाहङ्कारः इति। सोऽपि सात्विकाहङ्कारो, राजसाहङ्कार, तामसाहङ्कारश्चेति त्रिविधो भवति। सात्विक राजस तामस अहङ्काररूपेण एतेषां त्रयाणामपि वैकारिक तेजस भूतादिः इति नामान्तरमपि वर्तते। सात्विकाहङ्कारस्य कृते वैकारिकावस्था इति नाम, राजसाहङ्कारस्य कृते तैजसावस्था इति नाम, एवं तैजसः इति नाम, तामसाहङ्कारस्य कृते भूतादिः इति नाम। नामान्तरं तस्यैव अहङ्कारत्रयस्य नामान्तरत्रयम् इत्यर्थः। तत् किमर्थम् इति चेत् तदानीं वक्ति अत्र सृष्टिर्भवति खलु, तदानीम् अन्यस्य सहयोगः अपेक्षितः, एकेन सृष्टिर्न भवति, विषमतापि भवेत् खलु तत्र। अतः तेषु वैकारिक इति प्रसिद्धात् तैजस संज्ञक राजसाहङ्कार सहकृतात् सात्विकाहङ्कारात् एकादेशेन्द्रियाणि जायन्ते। सात्विकाहङ्कारः प्रथमः, द्वितीयः राजसाहङ्कारः, तृतीयः तामसाहङ्कारः। एवञ्च सात्विकाहङ्कारात् इन्द्रियाणां सृष्टिः, केषाम्? एकादश इन्द्रियाणां, पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि, एकम् अन्तरिन्द्रियम् इत्याहत्य एतेषाम् इन्द्रियाणां सृष्टिः सात्विकाहङ्कारात् भवति। परन्तु तस्य सहयोगः राजसस्य सहयोगः। सात्विकाहङ्कारस्य अपरं नाम किं? वैकारिकाहङ्कारः। अतः वैकारिकाहङ्कार इति यस्य नाम वर्तते तादृशात् सात्विकाहङ्कारात् इमानि इन्द्रियाणि शक्तानि भवन्ति। परन्तु तत्कृते राजसाहङ्कारस्य सहयोगः अस्ति। कः राजसाहङ्कारः? तैजस इति संज्ञकः। तैजस इत्येवं रूपेण नामान्तरेण प्रसिद्धः यः तैजसाहङ्कारः यो राजसाहङ्कारः वर्तते, तस्य सहयोगात् इत्यर्थः। नाम
अपरस्य सहयोगात् एतस्मात् जायते इत्यर्थः। नाम इन्द्रियाणि प्रकाशकानि खलु, प्रकाशभूयिष्ठानि, प्रमाणानि खलु इन्द्रियाणि, प्रमाणानि प्रकाशकानि, अतः अत्र सत्वमेव भवेत्। सृष्टिः भवति इति चेत् तदानीम् अन्यस्य सहयोगः नास्ति चेत् न भवति, अतः राजसाहङ्कारस्य सहयोगः। भूतादेः सम्बन्धः नास्ति इति न, शरीररूपेण विद्यते खलु, तस्य सम्बन्धः अस्ति एव, तस्मिन्नेव खलु इन्द्रियाणि सृष्टानि भवन्ति। अतः इन्द्रियाणां साक्षात् सम्बन्धः सृष्टौ इति चेत् सात्विकाहङ्कारेण सह सम्बन्धः। प्रकृतेः एव विकारः इन्द्रियं, प्रकृतिगत सात्विकाहङ्कारस्य विकारः। लोके प्रकाशभूयिष्ठान्यपि वस्तूनि वर्तन्ते, प्रकाशरहितानि केवलं जडरूपेण विद्यमानानि वस्तूनि अपि वर्तन्ते। तर्हि एवं रूपेण भिन्नभिन्न सृष्टिः कथम् इति मनसि आयाति चेत् तदर्थं तद् विभज्य उपदर्शयति। इदं शरीरमपि सृष्टिविषयः, शरीरगत इन्द्रियाण्यपि सृष्टिविषयः, इन्द्रियाण्यपि प्रकृतेः एव विकारः, शरीरमपि प्रकृतेः एव विकारः। तत्र अत्र नाम एतस्मिन् शरीरे तामसाहङ्कारस्य सम्बन्धः, एतस्मिन् इन्द्रिये सात्विकाहङ्कारस्य सम्बन्धः। अतः एकत्र प्रकाशता, अपरत्र अप्रकाशता। समझ में आ गया? अतः इमानि इन्द्रियाणि सृष्टानि भवन्ति, सात्विकाहङ्कारात् सृष्टानि भवन्ति, राजसाहङ्कारसहकृतात् इत्यर्थः। अतः वदति तैजससंज्ञकराजसाहङ्कारसहकृतात् सात्विकाहङ्कारात् इमानि एकादश इन्द्रियाणि जायन्ते। तर्हि एकैकस्यापि इन्द्रियस्य स्वरूपं किं? किं नाम इन्द्रियम्? ज्ञानेन्द्रिय कर्मेन्द्रिय रूपेण किमर्थं भेदः? अन्तरिन्द्रियम् इत्येवं रूपेण मनसः स्वीकारः कीदृशः? एतत् सर्वं तु अग्रे निरूपयति। तदनन्तरमेव राजसाहङ्कारसहकृतात् तामसाहङ्कारात् सृष्टिः कस्या इत्यादिकं निरूप्यते। अतएव चतुर्थो अवतारः किञ्चिदिव दीर्घः। चतुर्विंशति तत्त्वानां मध्ये बहूनां तत्त्वानां निरूपणमत्रैव खलु भवेत्। प्रकृतिः विस्तृता माया। तानि च द्रव्याणि षट् प्रकृते कालशब्दसत्त्वधर्मभूतयानि जीवेश्वरभेदान् तत्र जडाजडयोर्विभक्तयोर्मध्ये जडलक्षणमुच्यते। अमिश्रसत्त्वरहितं जडमिति तद्विधं प्रकृतिकालभेदात् तत्र सत्त्वरजतमोक्षयरूपाकृतिः साविद्यां षट्काविद्यामायानि शब्दवाच्या च गुणवैषम्यात् कार्योन्मुखावस्थाव्यक्तशब्देन उच्यते। तस्मान् महानुपद्यते स महान् सात्विकराजसतामसभेदान् त्रिधावस्थितः महतोऽहङ्कारोत्पद्यते सोऽपि सात्विकाहङ्कारो राजसाहङ्कारस्तामसाहङ्कारश्चेति त्रिविधो भवति। एतेषां त्रयाणां वैकारिकतेजसो भूतानीति नामान्तराण्यपि सम्भवति। तेषु वैकारिकैः प्रसिद्धाः नैतिकसंज्ञकराजसाहङ्कारसहकृताः सात्विकाहङ्काराः एकादशेन्द्रियाणि जायन्ते।